पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। इदानीम् अस्माकं वर्गस्य एतस्मिन् प्रकरणे यदा सन्धिवर्गः इति प्रकरणे अहं पश्यामि एषः कालांशः अन्तिमः कालांशः भवति। वयं गतदिवसे अहं स्क्रीन् शेर् करिष्यामि। सन्धिः इति विषयः तत्र अहं पश्यामि किञ्चित् वयम् अग्रे नीतवन्तः अग्रे गतवन्तः तदग्रे वयम् एकवारं के सन्धयः तत्र आसन् इति वयं स्मरामः। विसर्गसन्धिप्रकरणे सकारः इति एकः विषयः अनन्तरं कियत्पर्यन्तम् आगतं विषयत्रयं चर्चितम् इति मन्ये आहत्य पञ्चविषयाः सन्ति। विसर्ग एतत् सर्वम् उदाहरणम् अस्माभिः दृष्टं। तदनन्तरं जिह्वामूलीयविषयः अपि अस्माभिः चर्चितः। जिह्वामूलीयः उबध्मानीयः इति विषयः अपि चर्चितः। कस्यापि ध्वनिः आयाति। म्यूट् कृतवान्। एवं योग्य। तदनन्तरं पुनः इदम् अवधेयम् एषः रेफः इति विषयः अपि आगतः। अहं पश्यामि रेफः इति विषयः अपि रेफः चर्चितः वा? आं महोदय। पश्यामः इतः चर्चितः इति मन्ये। रेफः इति विषयः चर्चितः अस्माभिः। तत्र आ इत्येतौ वर्जयित्वा स्वरात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे रेफादेशः भवति इति उक्तम्। अव्ययसम्बन्धिनः ऋकारान्तस्य सम्बोधनसम्बन्धिनः विसर्गस्य अकारात् आकारात् परस्यापि रेफादेशः भवति। एषः विषयः चर्चितः। तस्य उदाहरणं पश्यतु। आ इत्येतौ विना स्वराः प्लस् विसर्गः प्लस् स्वराः मृदुव्यञ्जनानि ऋ भवति। यदा मुनिः इति मुनिरिति इति प्रयोगः भवति। मुनिः इति मुनिरिति इति तत्रापि अहम् उक्तवान् तत्र कश्चन नियमः अस्ति। ऋत्वस्यैव मुनिः इति साक्षात् विसर्गस्य रेफः न भवति। तदपि अहं किञ्चित् गतसप्ताहे सूचितवान्। अत्र कानिचन सूत्राणि त्यक्तानि सन्ति। कारणं तद् यत्र अस्माकं यदा पश्यतु अहं तत्र वदामि। तत्र एकं सूत्रमस्ति अहं दर्शयामि। एतत् पश्यतु। अत्र एकः नियमः अस्ति। सजुषोरुः इति एकं सूत्रमस्ति। तत्र किमस्ति? पदान्तस्य सकारस्य सजुष शब्दस्य च ऋत्वं स्यात्। पदान्ते यः सकारः भवति तस्य ऋत्वं भवति। यदा पश्यतु तत्र एवमस्ति। अत्र किमस्ति इदानीम् एतद् अस्माकं एकक्षणं मुनिरिति इति अस्ति। तर्हि तत्र प्रथमं किं भवति इत्युक्ते तत्र विसर्गस्य सकारः भवति। एकक्षणम् अहं तद् दर्शयामि भवन्ते। जस्ट्
तत्र एकं किञ्चित् दर्शयामि। यदा मुनिः इति अस्ति, पश्यतु। मुनिः प्लस् इति अस्ति। तस्य प्रक्रिया साक्षात् मुनिरिति इति नास्ति। तत्र किं भवति इत्युक्ते प्रथमं एतस्य विसर्गस्य स्थाने सकारः भवति। सकारः भवति चेत् विसर्जनीयस्य सः इति एकं सूत्रमस्ति। किं सूत्रमस्ति? नियमः अस्ति विसर्जनीयस्य सः इति सूत्रमस्ति। विसर्जनीयस्य सः इति पश्यतु। पदान्ते विद्यमानस्य विसर्गस्य खर्वर्णे परे सकारादेशः भवति इति अस्ति। भिन्न भिन्न नियमाः भवन्ति तत्र। द्वित्रिसूत्राणि सन्ति विसर्जनीयस्य सः इति। तर्हि तत्र पश्यतु, मुनि अत्र मुनिः इत्यत्र भिन्नः नियमः। अत्र एकः नियमः एषः अस्ति। अपरः नियमः यदस्ति, मुनि इति वस्तुतः विसर्गः अस्ति, सः मुनि प्लस् स इति अस्ति खलु। मुनि प्लस् सुप्रत्ययः अस्ति। तर्हि किं भवति? एतस्य मूलतः किं भवति? मुनि स इति अस्ति। ये सकारस्य स्थाने किं भवति? मुनि र इति एवं भवति। तदनन्तरं पुनः मुनिः इति अस्ति। एतस्य मुनिर् इति मुनिरिति इति भवति। पश्यतु एकक्षणं। मुनिरिति एवं प्रक्रिया भवति। मुनिरिति। तर्हि वयं तत्र किं कृतवन्तः? केवलं मुनिः इति मुनिरिति इति डैरेक्ट् विसर्गतः रेफः इति न भवति। तत्र किञ्चित् नियमः अस्ति तत्र। तद् एकवारं स्मर्तव्यं। तद् वयं यदा सिद्धान्तकौमुदी वा तादृशशास्त्रग्रन्थानाम् अध्ययनकाले वयं तद् अवगन्तुं शक्नुमः। सामान्यसन्धिनिमित्तं यदा प्राथमिकस्तरे सन्धिनिमित्तं मुनिः प्लस् इति मुनिरिति इति अस्ति। तदेव अहं गतदिवसेपि मम विसर्गसन्धिप्रकरणस्य आरम्भसमये अहम् उक्तवान्। अत्र सर्वेषां नियमानाम् उल्लेखः अत्र नास्ति इति अहम् उक्तवान्। यत् अनिवार्यमस्ति तत् केवलं तत्र दर्शयति। सो मुनिः इति मुनिरिति एतत् सर्वं वयं दृष्टवन्तः। धेनुः गच्छति, धेनुर्गच्छति, एतैर्भक्षितम् एतादृशानि उदाहरणानि सन्ति। अनन्तरम् अव्ययसम्बन्धी विसर्गः, स्वराः, मृदुव्यञ्जनानि। तत्रापि एवमेवमस्ति। पुनः अत्र इति उदाहरणं। पुनः अत्र इति अव्ययसम्बन्धी विसर्गः अस्ति। तर्हि पुनरत्र इति। प्रातः गच्छति, अव्ययसम्बन्धी अस्ति, प्रातर्गच्छति। पुनः ऋकारान्तशब्दस्य सम्बोधनसम्बन्धी विसर्गः तदपि अस्ति। पितः वन्दे। पितः इति सम्बोधनप्रथमा एकवचनं। पितः वन्दे, पितर्वन्दे। एतावत् पर्यन्तं वयं गतदिवसे दृष्टवन्तः। इदानीं लोपः इति कश्चन विषयः। लोपः इति विषयद्वयम् अस्माभिः द्रष्टव्यमस्ति। लोपः अनन्तरम् उकारः। लोपः अनन्तरम् उकारः इति सन्धिद्वयं विसर्गसन्धौ अन्तर्गतविषयः। लोपः इत्यस्य विषयं पश्यामः। तत्र लोपनियमः कः? आकारात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे अश् इति वदति। अश् प्रत्याहारः। अश् प्रत्याहारः इत्युक्ते अ इ उ ऋ लृ ए ओ ऐ औ ह य व र ल ञ म ङ ण न म झपञ् घटदश् ज ब ग ड द एतावत्पर्यन्तम् अश् प्रत्याहारः। ऐयुणारभ्य जपघटदश् पर्यन्तं ये वर्णाः भवन्ति ते अश् प्रत्याहारस्थवर्णाः। तर्हि तत्र सामान्यरूपेण किं भवन्ति? सर्वे स्वराः मृदुव्यञ्जनानि च। सर्वे स्वराः मृदुव्यञ्जनानि च। ज ब ग ड द। तर्हि आकारात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे लोपः भवति इति अस्ति। विसर्गस्य लोपः भवति। विसर्गस्य लोपः भवति अत्र।
आ इति अस्ति प्लस विसर्गः प्लस स्वराः अथवा मृदुव्यञ्जनानि तर्हि आकारस्य स्थाने तत्र लोपः भवति इति अस्ति। तत्र एवमस्ति, पश्यतु, बालाः अत्र इति अस्ति। बालाः अत्र, बालाः अत्र इति भवति चेत् तत्र किं भवति? बालाः इत्यस्मात् आकारान्तशब्दः, आकारः, तदनन्तरं विसर्गः, तदनन्तरं स्वरः। तर्हि किं भवति? तस्य विसर्गस्य स्थाने लोपः भवति। तर्हि बाला अत्र, बाला अत्र इति भवति। बाला अत्र इति भवति चेत् बालात्र, बालात्र इति सन्धिः न भवति, तत्र प्रकृतिभावः भवति। यथा अस्ति तथैव तिष्ठति। बाला अत्र तथैव तिष्ठति, अर्थात् तत्र सवर्णदीर्घः न भवति। अन्यथा बाला प्लस अत्र, यदा अत्र द्वौ आकारौ, तर्हि सवर्णदीर्घः भूत्वा बालात्र इति न भवति। यदस्य प्रकृतिभावः इति उच्यते। यथा पूर्वं तथैव अस्ति, बाला अत्र तद्वदेव तिष्ठति। लताः एधन्ते, लताः एधन्ते इति अस्ति। लताः एधन्ते इत्यत्र किं भवति? तत्रापि एवमेवम् आकारः, आकारात् परस्य विसर्गः, तत् विसर्गः आकारात् परः विसर्गः, तदनन्तरम् एधन्ते एकारः स्वरः। तर्हि लता एधन्ते इति तत्रापि विसर्गस्य लोपः। लता एधन्ते इति। ताः गच्छन्ति, मृदुव्यञ्जनमस्ति, अश् प्रत्याहारः। ताः गच्छन्ति, गकारः, गकारः इति मृदुव्यञ्जनं भवति। तर्हि ताः गच्छन्ति, तत्रापि एवमेवं विसर्गस्य लोपः भवति। ता गच्छन्ति। काव्येषु सर्वम् एतादृशप्रयोगाः द्रष्टुं शक्नुवन्ति भवन्तः। काव्यं वा श्लोकं वा सुभाषितं वा पठन्ति, तत्र एतादृशप्रयोगाः भवन्ति। सामान्यसम्भाषणे तु अधिकं न भवन्ति, साहित्यप्रयोगाः। वृद्धाः यान्ति, वृद्धाः यान्ति, हयवरट् य, वृद्धाः आकारः, तदनन्तरं विसर्गः, तदनन्तरं यकारः। तर्हि तत्रापि विसर्गस्य लोपः। वृद्धा यान्ति इति भवति, वृद्धा यान्ति इति भवति। तदनन्तरं पुनः अग्रे वयं पश्यामः अग्रिमः विषयः अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा स्वरे परे लोपः भवति। तदपि अस्ति। किमस्ति? ह्रस्व अकारः, ह्रस्व अकारः अस्ति। ह्रस्व अकारात् परस्य विसर्गस्य, ह्रस्व अकारात् परस्य विसर्गस्य किं भवति? अकारं वर्जयित्वा, अकारं वर्जयित्वा तत्र किं स्वरे परे, अकारं वर्जयित्वा स्वरे परे किं भवति? तत्रापि एवं विसर्गस्य लोपः भवति। तत्र एकवारं लक्षणं पुनः पश्यतु। किं किम् अस्ति तत्र? अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा स्वरे परे, यदा इ उ ऋ इति एतेषु कोऽपि वर्णः परे भवति चेत् तत्र लोपः भवति। पूर्वनियमम् आकारात् परस्य विषये आसीत्, एषः विषयः अकारात् परस्य अस्ति। यदा वयम् इतः पूर्वं दृष्टवन्तः आकारात् परस्य आसीत्, अत्र ह्रस्वाकारः, अत्र ह्रस्वाकारः इति विषयः। तर्हि तत्रापि नियमान् पश्यामः वयं। पश्यतु, अ प्लस् विसर्गः, तत्र अकारं विना स्वराः, तत्र अकारं विना स्वराः भवति चेत् लोपः भवति। यदा उदाहरणं रामः आगच्छति, रामः आगच्छति, तर्हि तत्र किं भवति? अत्र अकारः अस्ति, राम इत्यत्र ह्रस्व अकारः अस्ति, तदनन्तरं विसर्गः, तदनन्तरम् अकारं वर्जयित्वा स्वरः। अत्र आगच्छति इति अस्ति, आगच्छति इति अस्ति दीर्घः वर्णः। तर्हि किं भवति? अत्र विसर्गस्य स्थाने लोपः, विसर्गस्य लोपः भवति। विसर्गस्य लोपः भवति चेत् राम आगच्छति। एतादृशः प्रयोगः बहुत्र दृश्यन्ते, एतादृशः प्रयोगः बहुत्र दृश्यन्ते काव्येषु। राम आगच्छति, केचन वदन्ति अरे मुद्रणदोषः जातः, तत्र विसर्गः अस्ति न दृश्यते इति केचन वदन्ति। मुद्रणदोषः नास्ति, अयं सन्धिविषयः। तेन कारणेन जनाः टेक्स्ट् बुक् मध्ये विसर्गं स्थापयन्ति बुद्ध्या पेन् उपयुज्य, तथा कुर्वन्ति।
अहं दृष्टवान् बहुत्र, परन्तु एषः सन्धिनियमः एवमेवं भवति तत्। राम आगच्छति, रामागच्छति इति सन्धि अपि नास्ति, सवर्णदीर्घः न भवति अत्र, सवर्णदीर्घः अपि न भवति, प्रकृतिभावः भवति, यथा अस्ति तथा तिष्ठति। कृष्णः एति, कृष्णः एति, एवमेव समानं, कृष्ण एति इति भवति, कृष्ण एति इति भवति। इति लोपस्य एतद् द्वितीयः प्रकारः। तर्हि प्रथमप्रकारः कीदृशः? आकारात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने च परे लोपः भवति इति प्रथमः नियमः। अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा स्वरे परे लोपः भवति इति द्वितीयः नियमः। तृतीयः नियमः एवमस्ति, एषः सः इत्यनयोः पदयोर्विसर्गस्य अकारं विना यत्किंचित् वर्णे परेपि लोपः भवति इति अस्ति। तत्र विशेषनियमः अस्ति, अयं विशेषनियमः अस्ति। पश्यतु, एषः इच्छति, एषः इच्छति, तर्हि विसर्गः, विसर्गस्य लोपः एष इच्छति। कोऽपि वर्णः वा भवतु, एषः गच्छति, एष गच्छति, सः आगच्छति, तर्हि स आगच्छति, स तत्र, सः तत्र, सः तत्र, तत्रापि विसर्गस्य लोपः भवति, स तत्र, स तत्र इति भवति। तर्हि सर्वत्र पश्यतु, इदानीम् एषः तृतीयः नियमः अभूत्। 4-3 4 मध्ये चलति अस्माकं, 4 इति चत्वारः इति लोपः चलति। तत्र प्रथमम् आकारात् परस्य विसर्गस्य स्वरे मृदुव्यञ्जने परे लोपः भवति। द्वितीयम् आकारस्य विसर्गस्य अकारं वर्जयित्वा स्वरे परे लोपः भवति। तृतीयम् एषः सः इत्यनयोः पदयोः विसर्गस्य अकारं विना यत्किञ्चित् वर्णे परे अपि लोपः भवति इति विशेषनियमः। 4-4 महोदय, किमस्ति? 4-4 अस्ति तत्र। अकारं वर्जयित्वा, अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेफे परे लोपः भवति इति नियमः। किमस्ति? अकारं वर्जयित्वा, अर्थात् आकारः वा इकारः वा उकारः वा यः कोऽपि वा वर्णः भवेत्, अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य, स्वरात् परस्य विसर्गस्य रेफे परे लोपः भवति। लोपे कृते पूर्वस्वरः दीर्घः च भवति इति नियमः। पूर्वस्वरः किं भवति? दीर्घः भवति। अर्थात् किं किम् अत्र भवति? विसर्गस्य रेफे परे लोपः भवति। लोपानन्तरं तत्र यः स्वरः अन्ते भवति तस्य स्वरस्य दीर्घः, सः स्वरः दीर्घः भवति। यदा इकारः अस्ति, इकारात् परं विसर्गः अस्ति, तर्हि विसर्गस्य लोपः भवति। तदनन्तरम् इकारस्य स्थाने ई इति भवति। यदा तत्र उदाहरणं, यदा इतोपि अस्ति, अव्ययसम्बन्धिनः विसर्गस्य, अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि, तत्र एक अकात् परस्यापि किं भवति? लोपो भवति। अकात् परस्य इति अभवत्, तद् वस्तुतः अकारात् परस्य इति पठनीयम्। अकारात् परस्यापि लोपः भवेत् इति अस्ति, लोपः भवति इति अस्ति। अव्ययात् परस्य, अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि, एकक्षणं डाक्युमेण्ट् भवति, तर्हि एवं पठनीयमस्ति। अकारात् परस्यापि, अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि लोपः भवति इति अस्ति। रैट्? तर्हि वयं पश्यामः इदानीं, तस्यापि उदाहरणद्वयम् अस्ति अत्र। पश्यामः, अत्र 1-2 इति भवति। किम्? एकं तु अकारं विना स्वरः प्लस् विसर्गः,
अनन्तरं तस्मात् र भवति अर्थात् कथं नियमः अकारं विना स्वरः तस्मात् परः विसर्गः तस्मात् परः रेफः तर्हि विसर्गस्य लोपः भवति पूर्वस्य दीर्घः भवति पूर्वस्य दीर्घः भवति एतदहं प्रतिपादितवान् उदाहरणं पश्यतु कविः रचयति इति उदाहरणम् अत्र किं किं भवति पश्यतु निमित्तं पश्यतु अकारं विना स्वरः इत्युक्ते अत्र ईकारः तदनन्तरं विसर्गः तदनन्तरं रेफः रचयति इति अत्र रेफः तर्हि अत्र किं किं भवति विसर्गस्य लोपः भवति तदुत्तरम् इकारस्य दीर्घः भवति तर्हि कथं भवति प्रथमं तु कवि रचयति इति विसर्गस्य लोपः कृतः इदानीं दीर्घः कृतः कवी रचयति इति भवति भानुः राजते इति अस्ति भानुः राजते इत्यत्र किं भवति तत्र भानुः राजते इत्यत्र भानुः इति उकारः तदुत्तरं विसर्गः अनन्तरं रेफः तर्हि तस्य विसर्गस्य लोपः भवति भानु राजते इति भवति तदुत्तरम् उकारस्य दीर्घः भवति भानु राजते इति प्रयोगः भवति एतद् दृष्ट्वा कदाचित् अत्रापि मुद्रणदोषः वा इति भ्रमं कुर्वन्ति जनाः कारणं भानुः इति द्विवचनमस्ति भानुः भानवः तर्हि भानु राजते इति भानु इति द्विवचनं तदनन्तरं राजते इति एकवचनम् इति भ्रमः भवति तत्रापि जनाः मुद्रणदोषं पश्यन्ति येषाम् एतादृशज्ञानं नास्ति ते मुद्रणदोषं पश्यन्ति एकं तु तत्र भानु राजेते इति कुर्वन्ति भानु राजेते इति द्विवचनं कुर्वन्ति वस्तुतः अत्र द्विवचनं नास्ति कवी रचयति इति केचन कवी रचयतः तदेव शुद्धम् इति वदन्ति परन्तु अत्र एकवचनम् अस्ति सन्धि अस्ति एतद् वस्तुतः कुत्रचित् भ्रमः भवितुम् अर्हति भ्रमः मा भवतु इति कृत्वा एषः विषयः मनसि सर्वदा स्थापनीयः अन्यथा तत्र मुद्रणदोषं पश्यति अनन्तरम् एतत् सर्वं पुनः अस्माकं ज्ञानमपि दर्शयन्ति जनाः बहवः तत्र एषा समस्या अस्ति द्वितीयः विषयः अत्र उपविभागः पुनः रमते इति अस्ति अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि लोपः भवति अत्र अकारः अस्ति पश्यन्तु पूर्वोदाहरणे किम् आसीत् पूर्वोदाहरणे अकारं विना आसीत् अकारं विना स्वरः आसीत् अस्मिन् उदाहरणे तथा नास्ति अत्र पुनः रमते इति अस्ति पुनः रमते इत्यत्र अव्ययमस्ति पुनः रमते इति अकारः अकारं विहाय इति नियमः अत्र नास्ति अत्र अकारात् परस्य विसर्गस्य किं भवति रेफे परे लोपः भवति दीर्घः भवति पुनः रमते पुनारमते इति भवति पुनारमते इति अस्ति पुनारमते इति तत्र प्रयोगः भवति पुनारमते इति तत्र अस्ति तावदेव तस्मिन् विषये वक्तव्यमस्ति तदनन्तरं पुनः अग्रे किमस्ति इदम् अवधेयं किं विसर्गलोपे कृते निमित्तस्य सद्भावेपि स्वरसन्धिः न कर्तव्यः एतदहं प्रति उदाहरणम् अहम् उक्तवान् एतत् अर्थात् यत्र कुत्रापि विसर्गस्य लोपः भवति तदनन्तरं निमित्तम् अस्ति चेदपि यदा उदाहरणाय एकक्षणम् एतदेव पश्यामः
अत्र पश्यामः अत्र पश्यतु यदा बाला अत्र एतस्मिन् सन्दर्भे अहम् एतं नियमम् उक्तवान् तत्र किं लिखितमस्ति विसर्गलोपे कृते निमित्तस्य सद्भावे अपि स्वरसन्धिः न कर्तव्यः अत्र पश्यतु विसर्गस्य लोपः जातः बाला अत्र इति अभवत् यदा बालः अत्र इत्यत्र किं भवति तत्र एतद् एकवारम् उक्त्वा वयम् अग्रे गच्छामः पश्यतु बाल अत्र इति अस्ति खलु बाल अत्र इति बालाः दीर्घः अस्ति एवमस्ति भवतां रूपम् अनन्तरं बाल अत्र इति अस्ति अत्र विसर्गस्य लोपः जातः बाला अत्र इति भवति अत्र पश्यतु अत्रापि अकारः अस्ति अत्रापि अकारः अस्ति तदेव निमित्तसद्भावः इति निमित्तसद्भावः इत्युक्ते अत्र सवर्णदीर्घनिमित्तम् अत्र अस्ति अकस्सवर्णे दीर्घः अकारः तर्हि द्वयोः मध्ये सवर्णदीर्घः भवितुम् अर्हति तदर्थं निमित्तम् अस्ति तर्हि अत्र आचार्यः किं कथयति निमित्तसत्त्वे अपि अर्थात् निमित्तम् अस्ति चेदपि निमित्तस्य सद्भावे अपि अत्र किं न भवति स्वरसन्धिः न भवति अत्र यथा पूर्वं बाला अत्र इत्येव भवति तत्र सन्धि कार्यं न भवति इति तदेव तत्र अस्माकं विषयः आसीत् तत्र एतेन सह अयं विषयः अत्र समाप्तः इदम् अवधेयम् इति तत्र तद् वस्तुतः मया पूर्वं प्रतिपादितमस्ति इति कृत्वा पुनः वक्तव्यं नास्ति वयम् एकवारम् इदानीं किञ्चित् अपर एतत् डिवैस् उपयुज्य किञ्चित् तत् पश्यामः एकक्षणम् अहम् एतत् पश्यामि तत्रापि कानिचन इतोपि उदाहरणानि सन्ति अत्र पश्यतु कः सन्धिः अस्ति लोपसन्धिः इति अस्ति लोपसन्धिः इति एकक्षणम् एतत् उद्घाटयितुं समयः इतोपि एकः विषयः अस्ति उकारसन्धिः एतत् उद्घाटितम् इदानीं वयं पश्यामः तत्र किमस्ति एतद् वयं जानीमः तत्र एकवारं लोपसन्धेः प्रथमः नियमः अकारात् परस्य विसर्गस्य अकारं वर्जयित्वा अन्येषु स्वरेषु परेषु लोपः भवति. As we have seen in the introduction, Visarga Sandhi is where a Visarga undergoes a change. Technically, if we see from पश्यतु अत्र यदा सेवकः इति अस्ति यदा वयं दृष्टवन्तः तदेव एकवारं पुनः स्मरणाय सेवकः इति विसर्गस्य लोपः भवति तदनन्तरं सेवक इति भवति अत्रापि एवम् अस्ति निमित्तसद्भावः अस्ति सेवक इति अस्ति सेवक इति स्थिते तत्र पश्यतु निमित्तसद्भावः अस्ति गुणसन्धि तस्य कृते निमित्तसद्भावः अस्ति अत्र अकारः तदनन्तरम् इकारः तर्हि अकार इकारयोः मिलित्वा के से क इ आ इ ए भवितुमर्हति परन्तु अत्र सेवकेति इति प्रयोगः न भवति सेवक इति इत्येव भवति तदेव निमित्तसद्भावे सन्धि न भवति इति उक्तम् तत्र पुनः एतम् अन्य उदाहरणानि अपि सन्ति तत्र पश्यतु मैत्रेयः इच्छति मैत्रेय इच्छति बालः उत्तिष्ठति बाल उत्तिष्ठति रामः आगच्छति राम आगच्छति कृष्णः एति कृष्ण एति ग्रामः औत्तरेयः ग्राम औत्तरेयः इति तत्र रूल् 2 तदपि एकवारं शृणुमः द्वितीयः नियमः आकारात् परस्य विसर्गस्य परे च परे लोपः भवति तत्रापि एवम् उदाहरणमस्ति यदा बालाः अत्र एतद् उदाहरणं वयं दृष्टवन्तः इदानीं तेन कारणेन पुनः अत्र अधिकचर्चा न करणीया तत्र कानिचन उदाहरणानि दत्तानि सन्ति भवन्तः पश्यन्तु मोर् एक्साम्पल्स् पण्डिताः पठितुं शक्नुवन्ति भवन्तः पठितुं शक्नुवन्ति
पंडिताः राजन्ते राजन्ते पंडिता पंडिता राजन्ते राइट अग्रे पादपाः वर्धन्ते वर्धन्ते पादपा वर्धन्ते वर्धन्ते लताः एधन्ते एधन्ते लता लता एधन्ते एधन्ते ताः गच्छन्ति ताः ताः गच्छन्ति वृद्धाः यान्ति वृद्धा यान्ति अत्र विसर्गलोपे कृते स्वरसन्धयः न भवन्ति इति विशेषनियमः एतदपि अहम् उक्तवान् Please note, no further sandhi will happen after visarga is deleted. For example, Arjunaha plus Uvacha. The visarga is deleted according to rule 1 to give Arjuna Uvacha. Here, even though Akara is followed by Ukara, Gunasandhi will not take place. अत्र गुणसन्धिः When न the भवति words Saha and Eshaha are followed by any letter other than Akara, the Visarga gets deleted. For example, Saha plus Naraha gives Sa Naraha. Eshaha plus Yati gives Esha Yati. एवम् उदाहरणानि किञ्चित् अभ्यासं कृत्वा वयम् अग्रे गच्छामः एतावत् पर्याप्तम् एतत् सर्वनियमाः इदानीम् अत्र वयं चर्चां कृतवन्तः सर्वेषां नियमानां चर्चा जाता अत्र इदानीं भवन्तः पश्यन्तु इतः वयं कुर्मः कोकिलाः कोकिलाः अगायन् इति अस्ति अगायन् तृतीयम् तृतीयम् पठन्तु मेघाः आकाशे सन्ति मेघा आकाशे प्रथमं सन्ति प्रथमम् कारणम् अत्र सन्धि न भवति मेघाकाशे सन्ति इति द्वितीयं दृश्यते परन्तु तद् योग्यं नास्ति किमर्थं तत्र सन्धि कृता अस्ति अत्र सन्धि नास्ति अत्र एतत् प्रथममेव करेक्ट् भवति कर्मकराः कर्मकरा गच्छन्ति रैट् बालिकाः अनृत्यन् द्वितीयं पक्षिणः उड्डयन्ते पक्षिण उड्डयन्ते द्वितीयं छात्राः अस्मिन् छात्रा अस्मिन् द्वितीयं Didn't we do this? सेवकाः सेवकाः उद्यानं गच्छन्ति तृतीयं सेवका उद्यानं गच्छन्ति द्वितीयं वा तृतीयं तृतीयं प्रेक्षकाः अपश्यन् तृतीयं चतुर्थम् सन्धि न भवति शिक्षकाः अत्र प्रथमं शिक्षका अत्र बालकाः आनन्देन क्रीडन्ति विपरीतं भवति यदा सन्धिविच्छेदः लोपसन्धिविच्छेदः इति पश्यतु अत्र अस्ति एतस्य करेक्ट् करणीयमस्ति अस्माभिः एषः ददाति स गच्छति सः गच्छति प्रथमं हरीश उवाच राम आह्वयति रामः आह्वयति एष बालकः एषः बालकः वदति तृतीयं वृक्ष एधते वृक्षः एधते द्वितीयं
कृष्ण इच्छति कृष्णः इच्छति तृतीयं वामन ऐच्छत् वामनः ऐच्छत् द्वितीयं तत्र दोषः अभवत् तत्र उत्तरं करेक्ट् अस्ति तद् परन्तु यन्त्रसमस्या तत्र तद् साफ्ट्वेर् मध्ये ते कुत्र कनेक्ट् कृतवन्तः इति दुष्ट कनेक्षन् अभवत् वस्तुतः उत्तरं वामनः ऐच्छदेव परन्तु अहं पश्यामः कुत्र ते कृतवन्तः इति योजकस्तत्र दुर्लभः योजकदोषः पश्यतु अत्र कृतवन्तः एष गणेशः द्वितीयं द्वितीयं एषः गणेशः द्वितीयं एवं तद् अस्माकं दोषः नास्ति अत्र अत्र इतोपि एकं पठन्तु वाक्यं पठन्तु पठनाभ्यासः भवति एकं वृक्षं समारूढाः नानावर्णाः विहङ्गमाः प्रभाते दिक्षु गच्छन्ति तत्र का परिदेवना तत्र का परिदेवना इति अस्ति पश्यतु तत्र कथमस्ति प्रथमं नास्ति स्पेल्लिङ्ग् पश्यतु अनुक्रमः तत्र द्वितीयशब्दे दोषः अस्ति नानावर्णाः नास्ति प्रथमे नानावर्णः अस्ति द्वितीयमस्ति तदेव नीतिज्ञाः नियतिज्ञाः वेदज्ञाः अपि भवन्ति शास्त्रज्ञाः ब्रह्मज्ञाः अपि लभ्याः स्वाज्ञानज्ञानिनो विरलाः पश्यतु तृतीयं ब्रह्मज्ञा अपि एतदभवत् इदानीम् एतस्मिन् प्रकरणे वयम् अत्र उकारः भवति कुत्रचित् विसर्गस्य तदपि पश्यामः पश्यतु अत्र कुत्र भवति उकारः इति नियमः अस्ति अत्र अकारात् परस्य विसर्गस्य अकारे मृदुव्यञ्जने च उकारः भवति अकारात् परस्य विसर्गस्य अकारे परे अथवा मृदुव्यञ्जने च परे हश् प्रत्याहारः उकारः भवति उकारे कृते अत्र विशेषनियमः गुणसन्धिः अवश्यं करणीयः अत्र गुणसन्धिः अवश्यं करणीयः इति अस्ति यदा उदाहरणाय अकारे परे गुणानन्तरं पूर्वरूपसन्धिः अपि कर्तव्यः पूर्वरूपसन्धिरपि कर्तव्यः कथमिति वयं पश्यामः पूर्वरूपसन्धिरपि कर्तव्यः किञ्चित् विशेषनियमः एषः यदा अ प्लस् विसर्गः अ अथवा मृदुव्यञ्जनानि एषः अपवादनियमः अस्ति यदा उदाहरणं रामः अपि राम उ अपि इति भवति पश्यतु राम उ विसर्गस्य स्थाने उकारः भवति तर्हि राम उ अपि तर्हि गुणः कर्तव्यः तर्हि आ प्लस् उ ओ रामो अपि तदनन्तरं तत्र किं भवति पूर्वरूप एकादेशः रामोऽपि पूर्वरूपसन्धि वयं पठितवन्तः एवं प्रश्लेषं कृत्वा वयं पठितवन्तः तर्हि अत्र किं किं भवति विसर्गस्य स्थाने उकारः भवति उकारोत्तरं गुणः भवति गुणोत्तरं पूर्वरूपं भवति पूर्वरूपं भवन्तः जानन्ति प्रश्लेषः अवग्रहः एतद् वयं स्वरसन्धिप्रकरणे वयं पठितवन्तः रामो अपि रामोऽपि इति भवति एतत् एकः विशेषनियमः इतोपि एकम् उदाहरणं पश्यामः बालः हसति तत्र पश्यतु बाल उ हसति इति उकारः भवति तदनन्तरं किं भवति अकार उकारयोः स्थाने गुणः भवति तर्हि बालो हसति इति प्रयोगः भवति गुणः एव भवति तत्र हकारः भवति चेत् न भवति यदा
अकारे परे गुणानन्तरं पूर्वरूपसन्धिः भवति। अत्र पूर्वरूपसन्धिः न भवति, अकारे परे भवति। यदा रामः अपि इत्यत्र अकारः परे अस्ति, तेन कारणेन अत्र पूर्वरूपं भवति। अत्र हकारः परे अस्ति, हकारः परे अस्ति चेत् पूर्वरूपसन्धिः न भवति, प्रकृतिभावः यथा भवति तथैव तिष्ठति। बालो हसति इति कश्चन नियमः। अत्रापि कश्चन विशेषनियमः इतोपि अस्ति। निमित्तस्य सद्भावे अपि अव्ययसम्बन्धिनः ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनः च विसर्गस्य उकारः न भवति इति कश्चन नियमः। निमित्तस्य सद्भावे अपि यदि अव्ययसम्बन्धी भवति अथवा ऋकारान्त अव्ययसम्बन्धिनः ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनः च विसर्गस्य उकारः न भवति। यदा यदा पश्यतु, पुनरत्र, पुनः अत्र इति अस्ति, पुनरत्र, पुनः अत्र इति भवति, तर्हि तत्र एवं उकारः न भवति। अत्र पुनः अत्र, पुनरत्र इत्येव भवति। पुनः अत्र इत्यत्र पश्यतु, पुनः इति अकारः अस्ति, पुनः इति अकारात् परं विसर्गः अस्ति, विसर्गोत्तरं पुनः अकारः अस्ति, तथापि विसर्गस्य स्थाने उकारः न भवति, पुनरत्र इति भवति। कारणं तत्र किमस्ति, अव्ययम् अस्ति। द्वितीयम् उदाहरणं पश्यतु, प्रातः गच्छति, प्रातः गच्छति। अत्र प्रातः इति अस्ति, प्रातः इति अस्ति, तदनन्तरं पुनः गच्छति इति अस्ति, तत्र विसर्गः अस्ति, विसर्गस्य स्थाने किं न भवति, उकारः न भवति। कारणं प्रातः इत्यपि तत्र किमस्ति, अव्ययम् अस्ति। ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनः, ऋकारान्तशब्दः पितृ इति ऋकारान्तशब्दः, पितृ, हे पितृ, हे पितः, हे पितः अत्र, हे पितः अत्र इत्यत्र किं विसर्ग अकारः अस्ति, तदनन्तरं विसर्गः अस्ति, तदनन्तरम् अकारः अस्ति, तथापि तत्र रेफस्य स्थाने किं न भवति, उकारः न भवति। तदेव निमित्तस्य सद्भावे अपि निमित्ते वर्तमाने अपि अव्ययसम्बन्धिनः, तस्य उदाहरणद्वयं, पुनरत्र प्रादर्गच्छति, अत्र उभयत्रापि अव्ययं, तेन अव्ययसम्बन्धिनः विसर्गस्य किं न भवति, अव्ययसम्बन्धिनः विसर्गस्य उकारः न भवति। ऋकारान्तशब्दस्य सम्बोधनसम्बन्धिनः, अत्र हे पितः ऋकारान्तशब्दः सम्बोधनं, तर्हि हे पितः अत्र इत्यत्रापि विसर्गस्य स्थाने उकारः न भवति इति विशेषतया अस्माभिः अवधेयम्। तदेव इदम् अवधेयम् इति विषयः। एतेन सह अयम् उकारविषयः समाप्तः। इदानीं वयं कानिचन एकत्रित उदाहरणानि पश्यामः। एतस्य सम्बन्धी भिन्न विषयाः, तद्भवता सन्दर्भं दृष्ट्वा उत्तरं वक्तव्यम्। भूमिः तोयम्, इदानीं कीदृशसन्धिः भवति? अस्माभिः किं किं पठितमस्ति? स्मरतु एकवारं। सकारः, जिह्वामूलीय उपध्मानीयः, तदनन्तरं किमस्ति, लेपः, लोपः, तदनन्तरम् उकारः। एतेषु पञ्चसु किं भवति इति भवद्भिः वक्तव्यम्। अत्र किं भवति? भूमिस्तोयम्, पुस्तकं दृष्ट्वा न वक्तव्यम्। परीक्षा अस्ति, पुस्तकं क्लोस् कृत्वा स्थापयतु, अनन्तरं वदतु। भूमिस्तोयम् इति अस्ति, तदर्थमेव अहम् एकैकं दर्शयामि, तदा भवताम् अभ्यासः भवति। भवन्तः पुस्तकं दृष्ट्वा कृपया उत्तरं न वदन्तु, किञ्चित् स्मरणं कर्तुं प्रयत्नं कुर्वन्तु। पश्यतु, कीदृशसन्धिः अस्ति अत्र? सकारः, ततस्ततः, रैट्। अग्रे रेफः, रैट्, तैः अपि तैरपि रेफः। पितुरिच्छा, रैट्, रेफः।
गुरोः भाषणं गुरोर्भाषणं रेफः गुरोर्भाषणं रेफः हरिः अवदत् हरिरवदत् हरिरवदत् अवदत् हरिरवदत् कपिः कपिरपि रेफा कश्चित् कश्चित् सकारः भवति सकारस्य पुनः चकारः शकारः भवति कश्चित् बालाः धावन्ति कः लोपः विसर्गस्य लोपः देवाः आगच्छन्ति विसर्गस्य लोपः महोदय ओ विस्मरणं जातं प्रथम उदाहरणे हरिः तत्र किमर्थं लोपः न भवति इकारः अस्ति खलु अकारः नास्ति खलु इकारः अस्ति इति कः इदानीं लोपः शिवः वन्द्यः लोपः तत्र एव भवति लोपः नास्ति तत्र उकारः भवति शिव उ वन्द्यः शिवो वन्द्यः गजः गच्छति गजर् गच्छति गजर् गच्छति इति न भवति उकारः भवति गुणः भवति बाल हसति बालो हसति रामः जयति रामो जयति उकारः गुरुत्राता रेपः सकारः भवति न गुरुस्त्राता इति गुरुस्त्राता इति भवति नेक्स्ट அப்பா எதுக்கு அதெல்லாம் ட்ரை பண்றதுனா खादति लोपः सः खादति म्यूट् करोतु कृपया स खादति इति भवति एष आसीत् लोपः राइट सः अब्रवीत् पक्का लोपः एषः सः लोपः कश्चन विशेषनियमः पठितः विशेषनियमः पठितः सोऽब्रवीत् गुणः अपि भवति पूर्वरूपमपि भवति बालः तिष्ठति प्रकारः हे मातः ऋकार लोपः भ्रातः भ्रातर्गच्छ रेफः इति विसर्गसन्धयः अत्र समाप्तः इदानीं किञ्चित् अत्र महोदय मम एकः प्रश्नः अस्ति यकारः अपि आगच्छति खलु एषः प्लस् आगच्छति एषि आगच्छति यकारः आगच्छति खलु विकल्पेन उदाहरणं एषः आगच्छति एष यागच्छति भवति न तथा नास्ति एष यागच्छति इति न भवति सम्यक् महोदय न चिन्ता नास्ति पश्यतु अत्र वयं किं कृतवन्तः इदानीं पाठाः इत्यत्र केवलम् उकारादेशसन्धिः इति एकवारं पश्यामः एतदपि शीघ्रम् उकारादेशसन्धिः इति अस्ति
एतद् वयम् इदानीं दृष्टवन्तः उकारादेशसन्धिः इति एकवारं प्ले करोमि। उकारादेशसन्धिः अकारात् परस्य विसर्गस्य उकारादेशः भवति अकारे मृदुव्यञ्जने परे ततः गुणसन्धिः भवति परतः अकारः अस्ति चेत् पूर्वरूपसन्धिरपि भवति Ukaradesha sandhi. When visarga is preceded by harasva akara and is followed by harasva akara or mridu vyanjana, it is replaced by ukara. This ukara reacts with the akara which preceded the original visarga. Gunasandhi takes place to give okara. If the letter following the visarga happens to be a hrasva akara, then after doing gunasandhi, purvarupa sandhi will also take place. For example, in Ramaha plus api, visarga is preceded by hrasva akara and followed. उदाहरणानि अपि दृष्टवन्तः अनन्तरम् अभ्यासं कुर्मः एतस्य बालः हसति पश्यतु अत्र बालो हसति चतुर्थं सन्धि दीपो ज्वलति विनोदः ददाति विनोदो ददाति रामः राजा वयं तत् पठामः खलु रामो राजमणि सदा विजयते नमो नमः पश्यतु नमो नमः किमस्ति एतदस्ति नमो नमः इति शिवः वन्द्यः गच्छति रामः जयति रामो जयति पाठः भवति पाठो भवति तृतीय भूयः भूयः एतत् बहु प्रसिद्धमस्ति एतद् वयं साधारणतया श्लोकेषु सर्वम् एतादृशं द्रष्टुं शक्नुमः भवतो अदृष्टं भवतः अदृष्टं प्रथमं को कः चतुर्थं अर्थः सोऽब्रवीत् सः गजः अग्रतः प्रथमं अत्र कः अत्र द्वितीयं ततोपि वृद्धोऽहं एतत् केवलम् उदाहरणमस्ति अहं वृद्धः नास्मि सोऽहं इतोपि सोऽग्रजः सः अग्रजः प्रथमं द्वितीयं सम्यक् अस्ति भवन्तः इदानीं सन्धिविषयं सम्यक् पठितवन्तः सर्वभूतेभ्यः दत्वा सर्वभूतेभ्यः न भयं न भयं निर्वन वध्यते व्याघ्र निर्व्याघ्रं छिद्यते वनम्
निर्वनो प्रथम ओ अच्छा अच्छा एतत् निर्वनो पश्यामः निर्वनो वध्यते निर्वनो वद्यते निर्वनो वद्यते प्रथमम् प्रथमं आणि व्याघ्रो Right. निर्ताप तृतीयं व्याघ्रं व्याघ्रो व्याघ्रः व्याघ्रो प्रथमम् एवम् एतावदेव अस्ति एतादृश उदाहरणानि सन्ति इदानीम् अत्र सन्धिविषयः तत्र समाप्तः इदानीं किञ्चित् एकं विनोदाय किञ्चित् दर्शयामि केवलं विनोदाय दर्शयामि एकक्षणं भवन्तः जानन्ति यदा तत्र स्नेक् एण्ड् लैडर् इति एका क्रीडा भवति सा क्रीडा अत्र दत्ता अस्ति तदेकवारं किञ्चित् एकनिमिषद्वयम् अहं दर्शयामि तदनन्तरं वयम् अग्रे गच्छामः पश्यतु अत्र एवमस्ति अत्र एवं क्रीडितुं शक्यते अत्र एवं क्रीडितुं शक्यते यदि तत्र गच्छति तत्र एकः प्रश्नः पृच्छति यदि सर्पस्य मुखं गच्छति तर्हि तत्र एकः प्रश्नः पृच्छति भवन्तः करेक्ट् सन्धि वदन्ति चेत् भवन्तः रक्षिताः भवन्ति अन्यथा भवन्तः पुनः अधः आगच्छन्ति यदा वयं पश्यामः तत्र पश्यतु अत्र यदा डैस् कृतम् एवमेव गच्छति एतत् अग्रे एकम् उदाहरणाय दर्शयामि अहं भवन्तः अपि चिन्तयितुं शक्नुवन्ति एतादृशक्रीडाणां निर्माणमपि कर्तुं वयं शक्नुमः अहं पश्यामि कुत्रचित् दृष्ट्वा पश्यतु अत्र एकः सर्पस्य मुखे अस्ति इदानीम् एवं प्रश्नः पृष्टः एतस्य करेक्ट् उत्तरं वदति चेत् भवन्तः अग्रे गन्तुं शक्नुवन्ति अन्यथा भवन्तः अधः आगच्छन्ति तृतीय दर्शन इच्छा तृतीयं गुणसन् तर्हि पश्यतु इदानीं भवन्तः रक्षिताः अग्रे गन्तुं शक्नुवन्ति भवन्तः रक्षिताः अग्रे गन्तुं शक्नुवन्ति अन्यथा अधः गच्छन्ति स्म तर्हि इदानीं पश्यामः अग्रे इदानीं पश्यतु एकत्र आगतः इदानीं प्रश्नः कृष्णः चतुर्थमस्ति वा वयमेव कुर्मः कर्णे अवदत् इति चतुर्थमेव करेक्ट् अस्ति वयम् अन्यत् किमपि क्लिक् कुर्मः पश्यामः पश्यतु तद् गतम् अन्यत्र गतं तद् अन्यत्र गतम् एवं भवति एवम् अत्र क्रीडा भवति एतद् एवं पश्यतु एकवारम् एवम् एतादृशम् एवम् एकं विनोदाय अन्यत् किमपि अस्ति पश्यतु अत्र पश्यतु शकुन्तलाय अयच्छत् इति अस्ति शकुन्तलायै सत्यं शकुन्तलायै पश्यतु उपरि गतं पश्यतु शकुन्तलायै अयच्छत् इति भवतः डयस् उपरि गतम् एवं भवति एतादृशम् एवम् एका क्रीडा अस्ति अत्र भिन्न क्रीडाः भवन्ति यदा स्वरसन्धयः इति विषये परमपदम् इति अस्ति तस्य क्रीडायाः नाम तर्हि अत्र भिन्न क्रीडाः भवन्ति तावदेव वक्तव्यमस्ति इदानीम् एवं भिन्नक्रीडाः भवन्ति एतत् भवन्तः व्योमा तेषाम् एतत् CD अस्ति CD ROM इति अस्ति तत् भवन्तः अपि स्वीकर्तुं शक्नुवन्ति बहवः क्रीडाः सन्ति अत्र परन्तु एतत् सर्वम् इदानीम् एतत् वस्तुतः स्वयं क्रीडनीयं तदैव आनन्दः भवति अहं क्रीडामि भवन्तः पश्यन्ति चेत् तावान् आनन्दः न भवति परन्तु एवमेवं कर्तुं शक्यते इति एक सूचनानिमित्तम् अहम् एतत् दर्शितवान् एवं पदबन्धः अपि अस्ति तत्र पदबन्धः इत्यपि अस्ति एकं किञ्चित् समयं स्वीकुर्वन्ति एतत्
एकक्षणम्। भिन्नभिन्नक्रीडाः सन्ति, पदबन्धः अस्ति, नदीतरणम् अस्ति, सर्वत्र एवमेव अस्ति। एवम् एकः प्रश्नं पृच्छति, एकस्य प्रश्नस्य तस्य उत्तरं वक्तव्यं, तथा भवताम् एतद् भवति, अग्रे गमनं भवति। अस्तु न, वयम् इदानीम् एकं कन्क्लूड् कुर्मः वयम् एतस्य। इदानीम् एवं वयम् अस्माकम् आहत्य 15 वर्गाः जाताः इति मन्ये, अहं तथा पश्यामि। एतत् 15 वर्गेषु अस्माकं यत् पुस्तकमस्ति सन्धिः इति, तद् एकक्षणम्। मम तद् इदानीं तद् ओपन् अभवत्। एतद् अस्तु। इदानीं क्रीडितुं समयः नास्ति। सा क्रीडा उद्घाटिता, तस्य किञ्चित् चलति स्म कम्प्यूटर् स्क्रीन् मध्ये। तर्हि सन्धिविषयं वयम् इदानीम् अत्र अद्य वयं समापयामः एतेन वर्गेण सह। 15 वर्गाणाम् अस्माकम् एकः सीरीस् अस्ति, तद् पूर्णं यूट्यूब् मध्ये अस्ति। भवन्तः अन्य यदा कदापि भवतां द्रष्टुम् इच्छा अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। भवतां पर्फार्मेन्स् अपि द्रष्टुं शक्नुवन्ति, तत्र ममापि द्रष्टुं शक्नुवन्ति। एतावदेव। इदानीम् अस्माकं विषयद्वयं, यदा शत्रुशानच् इति विषयः समाप्तः, तदनन्तरम् इदानीं सन्धि इति विषयः समाप्तः। अग्रिमसप्ताहात् आरभ्य वयं कारकम् इति पुस्तकम् अधिकृत्य पठनस्य आरम्भं कुर्मः। तस्य कथं प्रेसेण्टेशन् इति अहं पश्यामि। कारकम् इति विषयं, कारक इति विषयोत्तरं पुनः समासः इति विषयः। एवम् अस्माकम् एतस्यां श्रेण्यां 4 विषयाः, शत्रुशानच्, अनन्तरं सन्धि, अनन्तरं कारकम्, अनन्तरं समासः, एवं वयं कुर्मः। एतद् वस्तुतः समासपर्यन्तं यदा भवति 21 समाप्तं भवति, अहं पश्यामि। कारणं तावान् कालः भवति, समासस्य कृते महान् कालः अपेक्षितः भवति, महान् कालः अपेक्षितः। तद् अत्यन्तदीर्घ विषयः भवति। तदा डिसेम्बर् पर्यन्तं समापयामः। इदानीं वयं मार्च् मासे स्मः। अस्तु, इदानीम् अत्र तिष्ठामः। मङ्गलश्लोकं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।